अहं पुरतः उपविशामि। ओ भवती पुरतः उपविशति, आगच्छतु आगच्छतु, भवती पृष्ठतः गच्छतु। माधुरी पुरतः उपविशति। माधुरी कुत्र उपविशति? माधुरी पुरतः उपविशति। अर्चना कुत्र उपविशति? अर्चना पृष्ठतः उपविशति। भवतः नाम किम्? मम नाम प्रसन्नः। आगच्छतु। भवत्याः नाम किम्? मम नाम प्रिया। प्रिया, आगच्छतु। प्रसन्नः मम दक्षिणतः अस्ति, प्रिया मम वामतः अस्ति। प्रसन्नः दक्षिणतः अस्ति, प्रिया वामतः अस्ति। दक्षिणतः वामतः ज्ञातम्? गच्छन्तु। हेमन्तः कुत्र अस्ति? हेमन्तः मम वामतः अस्ति। वरुणः कुत्र अस्ति? वरुणः मम दक्षिणतः अस्ति। दिलीपः कुत्र अस्ति? दिलीपः मम वामतः अस्ति। अर्चना कुत्र अस्ति? अर्चना मम वामतः अस्ति। शुभांगी कुत्र अस्ति? शुभांगी मम दक्षिणतः। माधुरी कुत्र अस्ति? माधुरी मम वामतः अस्ति। बहु समीचीनम्। वयम् इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। भवन्तः सर्वे पार्श्वे कः अस्ति इति वदेयुः। प्रसन्न, आरम्भं करोतु। दक्षिणतः कः अस्ति? मम दक्षिणतः हेमन्तः अस्ति। हेमन्त वदतु। मम दक्षिणतः मयूरः अस्ति। मम दक्षिणतः माधुरी अस्ति। मम दक्षिणतः दीप्ति अस्ति। मम दक्षिणतः प्रिया अस्ति। भवती वदतु। मम वामतः शुभांगी अस्ति। मम वामतः लक्ष्मी अस्ति। मम वामतः श्रवन्तः अस्ति। मम वामतः वरुणः अस्ति। मम वामतः नवीनः अस्ति। दक्षिणतः मम दक्षिणतः दिलीपः अस्ति। मम दक्षिणतः विजयः अस्ति। मम दक्षिणतः अर्चना अस्ति। मम दक्षिणतः महती अस्ति। मम दक्षिणतः अहल्या अस्ति। आकाशः उपरि अस्ति, भूमिः अधः अस्ति। आकाशः कुत्र अस्ति? आकाशः उपरि अस्ति। भूमिः कुत्र अस्ति? भूमिः अधः अस्ति। स्वर्गः उपरि अस्ति, पातालम् अधः अस्ति। स्वर्गः कुत्र अस्ति? स्वर्गः उपरि अस्ति। पातालं कुत्र अस्ति? पातालम् अधः अस्ति। उपरि अधः। एतद्विषये अन्यम् अभ्यासं कुर्मः इदानीम्। अत्र कानिचित् पुस्तकानि सन्ति। किं पुस्तकं कस्य उपरि अस्ति वयम् इदानीं वदामः। रघुवंशः रामायणस्य उपरि अस्ति। रघुवंशः कुत्र अस्ति? रघुवंशः रामायणस्य उपरि अस्ति। ब्रह्मसूत्रं कुत्र अस्ति? ब्रह्मसूत्रं रघुवंशस्य उपरि अस्ति। महाभारतं कुत्र अस्ति? महाभारतं ब्रह्मसूत्रस्य उपरि अस्ति। ब्रह्मसूत्रं महाभारतस्य अधः अस्ति। ब्रह्मसूत्रं कुत्र अस्ति? ब्रह्मसूत्रं महाभारतस्य अधः अस्ति। रघुवंशः कुत्र अस्ति? रघुवंशः ब्रह्मसूत्रस्य अधः अस्ति। रामायणं कुत्र अस्ति? रामायणं रघुवंशस्य अधः अस्ति। बहु समीचीनम्। इदानीम् अन्यम् एकम् अभ्यासं कुर्मः। वामतः, दक्षिणतः, पुरतः, पृष्ठतः विषये अहं वदामि, अभिनयं करोमि। भवन्तः अपि वदन्तु, अभिनयं कुर्वन्तु। पुरतः, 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 पृष्ठतः, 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 वामतः, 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 दक्षिणतः, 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 उपरि, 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 अधः, अधः, अधः। अहं पाठयामि, अनुसरतु।
एवं तिष्ठतु। पुरतः पुरतः पृष्ठतः पृष्ठतः पुरतः पुरतः पृष्ठतः पृष्ठतः दक्षिणतः दक्षिणतः वामतः वामतः दक्षिणतः दक्षिणतः वामतः वामतः हस्तम् एवं करोतु। एवं पुरतः पुरतः पृष्ठतः पृष्ठतः पुरतः पुरतः पृष्ठतः पृष्ठतः दक्षिणतः दक्षिणतः वामतः वामतः दक्षिणतः दक्षिणतः वामतः वामतः पुरतः पृष्ठतः वामतः दक्षिणतः उपरि अधः। ये सब दिशा संबंधित अव्यय है। वयम् इदानीम् एकं सुभाषितं शृणुमः। उपकारिषु यः साधुः साधुत्वे तस्य को गुणः अपकारिषु यः साधुः स साधुरिति कीर्तितः उपकारिषु यः साधुः साधुत्वे तस्य को गुणः अपकारिषु यः साधुः स साधुरिति कीर्तितः। वयम् इदानीं यत् सुभाषितं श्रुतवन्तः तस्य अर्थः एवम् अस्ति। लोके केचन जनाः अस्माकम् उपकारं कुर्वन्ति, अन्ये केचन अपकारं कुर्वन्ति। ये उपकारं कुर्वन्ति तेषां विषये सर्वे सन्तुष्टाः भवन्ति, तेषां विषये साधुत्वं दर्शयन्ति एव। किन्तु यः अपकारं करोति तस्य विषये अपि यः साधुत्वं दर्शयति, यः तस्यापि उपकारं करोति सः वस्तुतः साधुः। अन्यथा यः मम उपकारं करोति तस्य अहम् उपकारं करोमि चेत् तत्र साधुत्वं किमपि नास्ति। यः अपकारं करोति तस्यापि यः उपकारं करोति सः वस्तुतः साधुः। हम तो साधारण व्यक्ति हैं जो हमारा उपकार करते हैं, उसके बदले में हम भी उनका उपकार करते हैं। पर दुनिया में कुछ ऐसे भी सज्जन और साधु व्यक्ति हैं जो अपने अपकार करने वाले व्यक्ति का भी उपकार करते हैं। वास्तव में यही महान व्यक्ति की महानता है। एकः ग्रामः अस्ति। ग्रामे एकः धनिकः अस्ति। सः महान् धनिकः। तस्य सुन्दरं भवनम् अस्ति, पत्नी अस्ति, पुत्राः सन्ति, गृहे सेवकाः सन्ति, कृषिभूमिः अस्ति, सर्वमपि अस्ति। तस्य कापि न्यूनता नास्ति। अतः सः सर्वदा उपविशति, तथा सः धनिकः तिष्ठति। परन्तु आश्चर्यं नाम तस्य समीपे सर्वमपि अस्ति, किन्तु सः धनिकः निद्रां न प्राप्नोति। रात्रौ निद्रामेव कर्तुं सः न शक्नोति। एकदा सः स्वगृहे उपविष्टवान् आसीत्, चिन्तनं कुर्वन् आसीत्। तस्मिन्नपि दिने तस्य निद्रा न आगता। किमर्थं मम एवं भवति इति तस्य मनसि महती चिन्ता उत्पन्ना। तस्मिन्नेव समये दूरतः सः एकं गीतं शृणोति। मधुरं गीतम् आसीत्। कः एवं गायति इति सः न जानाति। तथापि
पश्यामि इति चिन्तयित्वा सः गीतस्य ध्वनिम् अनुसरन् अग्रे अग्रे गच्छति। तस्य गृहतः समीपे एव एकं कुटीरं पश्यति सः। तस्मिन् कुटीरे कश्चन निर्धनः आसीत्। सः तत्र शयनं कृतवान् आसीत्। शयनं कृत्वा भित्तिम् आलम्ब्य शयनं कृत्वा उच्चैः गायन् आसीत्। सन्तोषेण सः गायति। तस्य मुखे सन्तोषः दृश्यते। तद्दृष्ट्वा धनिकस्य आश्चर्यं भवति। अतः सः प्रश्नं पृच्छति, भोः मित्र, भवान् एतावता आनन्देन गायन्नस्ति, भवतः आनन्दस्य किं कारणम् इति पृच्छति। तदा सः निर्धनः उत्तरं वदति, महाशय, मम समीपे धनं किमपि नास्ति, सत्यं, तद् अहं जानामि, किन्तु अहं बहिः पश्यामि, प्रकृतिं पश्यामि। इदानीं प्रकृतिः कथं शोभते। वसन्तकालः अस्ति, सर्वत्र पुष्पाणि विकसन्ति, भ्रमराः सञ्चारं कुर्वन्ति। वसन्तकालस्य सौन्दर्यं सर्वत्र दृश्यते। एतद् अस्ति, अहं तद् पश्यामि। भवान् वस्तुतः किं करोति? मम समीपे तत् नास्ति, एतत् नास्ति, अन्यत् नास्ति, तदेव चिन्तनं करोति। यद्यपि भवतः समीपे बहु बहु अस्ति, तथापि भवान् यत् नास्ति तस्य विषये चिन्तनं करोति, अतः दुःखम् अनुभवति। अहं यत् अस्ति तस्य विषये चिन्तनं करोमि, अतः अहं सुखम् अनुभवामि। एतदेव रहस्यम् इति निर्धनः वदति। तस्य वचनं श्रुत्वा धनिकस्य ज्ञानोदयः भवति। सत्यमेव खलु, वयं सर्वदापि यद् अस्ति तस्य विषये चिन्तनं कुर्मः चेत् सन्तोषम् अनुभवामः। यत् नास्ति तस्य विषये एव चिन्तनं कुर्मः चेत् वयमपि दुःखम् अनुभवामः। कथायाः अर्थः ज्ञातः? धन्यवादः। नमो नमः।